नमस्कार, मेरे नए ब्लॉग में फिर से आपका स्वागत है। मेरा नाम है कमलेश सती, आप देख रहे हैं पवन हंस ब्लॉग। आज की ब्लॉग की शुरुआत होगी नए अंदाज में, तो चलिए आज हम एक नए अंदाज में ब्लॉग की शुरुआत करेंगे, तो आप बने रहिए। सर्वेशां कृते नमो नमः। नूतन चलचित्राणि भवतः सर्वेशां स्वागतं कुर्मः। मम संगे अर्जुन महोदय अस्ति एवं मम नाम कमलेशः अस्ति और अहम अद्य अल्मोड़ातः हल्द्वान्यां प्रति गच्छामि। एवं मार्गे किं किं भवति अहं भवतः कृते प्रदर्शनं कुर्मः, पश्यतु सर्वेषां। नमो नमः, समेषां स्वागतम् अस्मिन् चलचित्रे। वयम् इदानीं स्मः अत्र अल्मोड़ातः किञ्चित् अग्रे लोधिया नामक स्थाने। इतः वयं तत्र हल्द्वान्यां प्रति गच्छामः। भवतां समेषां पुनः स्वागतम् अस्मिन् चलचित्रे। नमो नमः। अद्य समये अहं द्वे जनः अत्र अल्मोड़ा मध्ये अस्मि और अग्रे अहं हल्द्वान्यां प्रति गच्छामि, तो मार्गे किं किं भवति भवतः कृते अहं वदामि। एषः अल्मोड़ा नगर मध्ये रामकृष्ण कुटीर आश्रम अस्ति। आश्रमतः अल्मोड़ा नगरस्य बहु सुंदर चलचित्रम अहम प्रदर्शन कुर्मः अद्य समये। मम मित्र अस्ति अर्जुन महोदय, तो अग्रे किं भवति अर्जुन महोदय उक्तवान्। मित्राणि, अत्र इदानीं बहु शैत्यं भवति अत्र अल्मोड़ायाम् इव आवाम इतः गतवन्तौ, पुनः गच्छन्तौ स्मः, पुनः हल्द्वानीं प्रति वयं प्राप्स्यावः। पुनः भवतां स्वागतम् अत्र अस्मिन् चलचित्रकार्यक्रमे। तु इदानीं भवन्तः पश्यन्तु अस्माकम् उत्तराखण्डस्य पर्वतीयक्षेत्रे अल्मोड़ा जनपदतः किञ्चित् अग्रे स्थानं। विविध अत्र पर्वताः अत्र दृश्यन्ते, इतोपि अत्र वृक्षाः अपि बहु उत्तमः वृक्षाः सन्ति। तु एकवारं भवन्तः सर्वे पश्यन्तु, एतत् स्थानमस्ति सुन्दरं बहु रमणीयम् इदं स्थानम्। इदानीं सूर्यास्तः भवति, तु सूर्यास्तस्य इदानीं वेला अस्ति। अस्यां वेलायां वयम् अत्र साक्षात् हिमालये पर्वतराज हिमालय इत्यस्य दर्शनं वयं कुर्मः। बहु उत्तमः दृश्यते इतः हिमालयः, पुनश्च अत्र वृक्षाः बहु उत्तमाः, इतोपि पर्वताः अपि रम्याः सन्ति पर्वतीयप्रदेशे अल्मोड़ा जनपदे। भवतां समीषाम् एव सुस्वागतम् अस्ति। यदि अत्र आगन्तुं भवन्तः इच्छन्ति चेत् तु अत्र आगच्छन्तु। हल्द्वानीतः इतः हल्द्वानी नाति दूरमस्ति, अपि तु निकटे एव अस्ति। तु रमणीयम् इदं स्थानं, विविधवृक्षेषु पुष्पाणि विकसन्ति अत्र साक्षात् इव दृश्यते अस्मिन् चित्रे। तु पश्यन्तु एवं प्रकृतेः आनन्दं वयं स्वीकुर्मः। अस्तु, धन्यवादः। अद्य समये सायंकाले पञ्चवादने अभवत् और अहम् एवं अर्जुन महोदय हल्द्वान्यां प्रति गच्छामि। समयम् अपि अधिकम् अभवत्, तो अग्रे किं किं भवति अहं भवतः कृते सूचना प्रेषयामि चलचित्रमध्ये। एषः अल्मोड़ा मध्ये स्वामी विवेकानंद स्मारक विश्राम गृह अस्ति। अत्र विवेकानंद महोदय पूर्वे आगतवान्। अद्य समये अहं खैरना मध्ये अस्मि, शैत्यमधिकम् अभवत्। खैरना मध्ये किञ्चित् जलपानं भवति, अग्रे प्रस्थानम्। अद्य समये अहं द्वे जनाः खैरना मध्ये अस्मि और समयम् अपि अधिकम् अभवत्, सार्धषड्वादनं
सार्ध षड्वादन अभवत्, जलपानम अभी अभवत् और अग्रे हल्द्वानियां प्रति गमिष्यति द्वये अपि जनाः। शैत्यमपि अधिकम् अभवत्, अत्र किमपि वक्तुम् इच्छन्ति किम्? इदानीं तु किमपि वक्तुं न इच्छामि, अनन्तरं वदामः। इदानीं यात्रायाः मध्ये किमपि? यात्रायां तु शैत्यम् अत्यधिकम् अनुभूतं, पुनश्च अत्र जलपानं चायपानम् इत्यादि अस्माभिः कृतं, पुनः इतः गमनं साक्षात् अद्य एव। अल्मोडातः खैरना मध्ये मार्ग बहु कठिनमार्गम् अपि अस्ति, जीर्णशीर्णम् अपि बहु अधिकं मार्गमपि अस्ति, ये कारणात् अधिकसमयं तत्र लभ्यते। अद्य समये खैरना मध्ये अस्मि, अग्रे तु मार्गं सम्यक् अस्ति, समयम् अधिकम् अभवत्, तु मिलामः अग्रे। इदं मन्दिरं बहु सुन्दरं, बहु प्रसिद्धम् इदं मन्दिरम्। एतत् मन्दिरमस्ति बाबा नीम करोदी इत्यस्य साधुः। एषः एतत् मन्दिरं बहु उत्तमम्। इदानीं रात्रेः समयः अस्ति, समयः मन्ये सार्धसप्तवादनम् इति जातम्। अस्य मन्दिरस्य वैशिष्ट्यम् अस्ति यत् अत्र बाबा नीमकरोरी नाम्नः एकः साधुः अत्र अस्य मन्दिरस्य स्थापनाम् अकरोत्। इदम् आपणं बहु सुन्दरम्, अत्र सर्वत्र एव बाबा नीमकरोरी इत्यस्य चित्राणि विक्रेतुम् अत्र आपणिकः स्वस्य विपण्यां स्थिताः सन्ति। इदानीम् इतः बहु दूरात् एव जनः अस्य मन्दिरस्य दर्शनार्थम् आगच्छन्ति। इदानीम् आरतिक्यम् इत्यादयः भवति एव। अद्य समये भीमताल् मध्ये प्राप्तवान्, समयम् अपि अधिकम् अभवत्। इदं बहु सुन्दरं दृश्यमस्ति भीमतालस्य। अधुना समयः 8 इति जातम्। अत्र जले एव विद्युत् दीपानां चित्रं भवन्तः अत्र द्रष्टुं शक्नुवन्ति। बहु सुन्दरम् उत्तमं च दृश्यम् एवं प्रतीयते यथा जले विद्युतः अस्ति, एवमेव दीपावल्याः पर्वः इति दृश्यते साक्षात्। यद्यपि दीपावलीपर्व नास्ति अधुना, परञ्च जले एतादृशं चित्रम् आगच्छति यत् सर्वत्र दीपावल्याः एव दीपाः प्रज्वालिताः सन्ति। अस्तु, अद्य समये भीमताले प्राप्तवान्, शैत्यमिदं दृश्यम् अधिकम् अभवत्, अधिकं बहु अधिकम् एव। अधुना तु शैत्यम् एतादृशम् अस्ति यत् अग्निना विना तु जीवनं दुर्वहम् एव। अद्य समये द्वे जनाः द्विचक्रिका यानं मध्ये अस्ति, तो शैत्यं बहु आम् यानेन द्विचक्रिकायानेन आगतवन्तौ अत्र, पुनश्च हल्द्वानीं प्रति साक्षात् गमनमस्ति। अस्तु, तर्हि मिलामः अग्रिमे चलचित्रे। अस्तु, नमो नमः। नमो इदानीम् आवां हल्द्वान्यां प्राप्तवन्तौ। इदं हल्द्वान्याः दृश्यमस्ति, अत्र यानानि चलन्ति, यानचालकः अपि बहु आनन्देन अत्र भ्रमन्ति। एवम् आवाम् अत्र प्राप्तवन्तौ आवां हल्द्वान्यां दृष्ट्वा प्राप्तवन्तः अल्मोडातः। सार्धत्रिहोरा इत्यस्य समयः, ततः वयम् आगतवन्तौ। इदानीम् अत्र शैत्यं तु न अनुभूयते, परञ्च अत्र आनन्दः आयाति। महोदयः किमपि वक्तुमिच्छति चेत्
द्वे जना हल्द्वानीयं प्राप्तवन्तः अन्ये सर्वेषां कृते नमो नमः यदा भवतां इत्यस्य चलचित्रः शोभनं वर्तते तर्हि भवान् लाइक शेयर सब्सक्राइब इति कुर्वन्तु अन्ये अग्रे द्वितीय वीडियो मध्ये सर्वेषां मिलामः सर्वेषां कृते नमो नमः पुनः मिलामः राधे राधे नमो नमः।